हेराम्बासुरपूजितो गुणमयो लम्बोदरा श्रीयुतो श्रीशोण्डो गजकर्णको गजमुखो गम्भीरविद्यो गुणी गौर्या पुत्र गणेश्वरो हरसुतो गोविन्द पूजाकृतो यात्रा जन्म विवाह यज्ञ समये पूजात् सदा मङ्गलम्। तत्रैव गङ्गा यमुना च तत्र गोदावरी सिन्धु सरस्वती सर्वाणि तीर्थानि वसन्ति यत्राच्युतोदार कथा प्रसङ्गः। यं शैवा समुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बोधयति प्रमाणपटवः करतेति नैयायिका। अरहरनीत्यथ जैन शासनरता करमेति मीमांसका। सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः, त्रैलोक्यनाथो हरिः। युधिष्ठिर उवाच वन्दे विष्णुं प्रभुं साक्षान् लोकत्रय सुखप्रदं विश्वेशं विश्वकर्तारं पुराणं पुरुषोत्तमं पृच्छामि देवदेवेश संशयोऽस्ति महान् मम। लोकानां तु हितार्थाय पापानां च क्षयाय च मार्गशीर्षे पक्षे किं नामैकादशी भवेत्। कीदृशश्च विधिस्तस्याः को देवतस्तत्र पूज्यते। एतदाचक्ष्व मे स्वामिन् विस्तरेण यथा तथम्। श्रीकृष्ण उवाच सम्यक् पृष्टं त्वया राजन् साधु ते विपुलं यशः। कथयिष्यामि राजेन्द्र हरिवासरमुत्तमम्। उत्पन्ना शासिते पक्षे द्वादशी मम वल्लभा। मार्गशीर्षे समुत्पन्ना मम देहान्नराधिप। सुरासुरवधार्थाय प्रख्याता मम वल्लभा। कथिता सा मयाश्चैव त्वदग्रे राजनसत्तमः। पूर्वमेकादशी राजैस्त्रैलोक्ये सचराचरे मार्गशीर्षे सिते पक्षे चोत्पत्तिरिति नामतः। अतः परं प्रवक्ष्यामि मार्गे शीर्षसितां तथा मोक्षदा नाम्नाति विख्यातां सर्वपापहरां पराम्। एवं दामोदरं तस्यां पूजयेच्च प्रयत्नतः तुलस्याः मञ्जरीभिश्च धूपदीपैर्मनोरमैः। शृणु राजेन्द्र वक्ष्यामि कथां पौराणिकीं शुभां यस्या श्रवणमात्रेण वाजपेयफलं भवेत्। अधोगतिं गता ये वै पितृमातृसुतादयः। अस्याः पुण्यप्रभावेन स्वर्गं याति न संशयः। एतस्मात् कारणाद् राजन् महिंसां मानं शृण्वत्तत्। चम्पके नगरे रम्ये वैष्णव्यैषु विभूषितै वैखानसिते राजर्षिपुत्रवत् पालयन् प्रव्रज्याम्। द्विजाश्चन्याः चतुर्वेदपरायणा। एवं स्वराज्यं कुर्वाणो रात्रौ तु स्वप्नमध्यतः ददर्श जनकं स्वं तु अधोयो निगतं नृपः। एवं दृष्ट्वा तु तं तत्र विस्मयोत्फुल्ललोचना कथयामास वृत्तान्तं द्विजाग्रे स्वप्न सम्भवम्। राजोवाच मया तु स्वपिता दृष्टो नरकं पतितो द्विजाः। तारस्वेति मां तात अधोयो निगतं सुतम् इति ब्रुवाणः स तदा मया दृष्टः पिता स्वयम्। तदा प्रभृति भो विप्रा नाहं शर्म लभाम्यहो। एतद्राज्यं मम महिल सह्यसमुखं तथा अश्वागजारथांश्चैव न मां रोचान्ति सर्वथा। न कोशोऽपि सुखायेति न किञ्चित् सुखदं मम। न सुता मह्यं रोचन्ते द्विजसत्तमाः। किं करोमि क्व गच्छामि शरीरं मे तु दह्यते। दानं व्रतं तपो योगो येनैव मम पूर्वजाः। मोक्षमायान्ति विप्रेन्द्रास्तद्देव कथयन्तु मे। किं तेन जीविता लोके सुपुत्रैर्बलीयसा। पिता तु यस्य नरके तस्य जन्म निरर्थकम्। ब्राह्मणाः ऊचुः पर्वतस्य मुनेरत्र आश्रमो निकटे नृप। गम्यतां राजशार्दूल भूतं भव्यं विजानतः। तेषां श्रुत्वा ततो वाक्यं विष्णो राजसत्तमः। जगाम तत्र यत्रासौ आश्रमे पर्वतो मुनिः। ब्राह्मणैर्वैष्टितैः शान्तैः प्रजाभिश्च समन्ततः। आश्रमो विपुलस्तस्य मुनिभिः सन्निषेवितः। ऋग्वेदिभिर्याजुषैश्च सामाथर्वणकोविदैः वेष्टितो मुनिभिस्तत्र द्वितीय इव पद्मजः। दृष्ट्वा तं मुनिशार्दूलं राजा वैखानसस्तदा। जगाम चावनिं मूर्ध्ना दण्डवत् प्रणनाम च। पप्रच्छ कुशलं तस्य सप्तस्वङ्गेष्वसौ मुनिः। राज्ये निष्कण्टकत्वं च राजसौख्यसमन्वितम्। राजोवाच तव प्रसादाद् भो विप्र कुशलं मेऽङ्ग सप्तके बिभेह्वनुकूलेषु कश्चिद् विघ्न उपस्थितः। एतन्मे संशयं ब्रह्मन् प्रष्टस्त्वां च समागतः। एवं श्रुत्वा नृपवचः पर्वतो मुनिसत्तमः। ध्यानस्ते मिततेन्नोऽसौ भूतं भव्यं व्यचिन्तयन्। मुहूर्तमेकं ध्यात्वा च प्रत्युवाच नृपोत्तमम्। मुनिरुवाच जानेऽहं तव राजेन्द्र पितुः पापं विकर्मणः। पूर्वजन्मनि ते पित्रो सपत्नीकृतद्वेषतः। कामासवर्तनेन चैकस्या ऋतुभङ्गकृतः स्त्रियाः। त्राहि देहीति जल्पन्त्यान् ऋतुदानं नराधिप। तेन वै तव पित्रा तु न दत्तो ऋतुराग्रहात्। कर्मणा तेन सततं नरके पतितो ह्यहम्। राजोवाच केन व्रतेन दानेन मोक्षस्तस्य भवेन्मुने। निर्यात पापसंयुक्तास्तन्मामाचक्ष्व पृच्छतः। मुनिरुवाच मार्गशीर्षेशिते पक्षे मोक्षानाम्नी हरेस्तिथिः। सर्वैस्तु तद्व्रतं कृत्वा पित्रे पुण्यं प्रदीयताम्। तस्याः पुण्यप्रभावेन मोक्षस्तस्य भविष्यति। मुनेर्वाक्यं ततः श्रुत्वा नृपः स्वगृहमागतः। आग्रहायनिकी शुक्ला प्राप्ता भरतसत्तम। अन्तःपुरचरैः सर्वैः पुत्रैर्दारैस्तथा नृपः। व्रतं कृत्वा विधानेन पुण्यं दत्त्वा नृपाय तत्। तस्मिन् दत्ते महापुण्ये पुष्पवृष्टिरभूद्दिवः। वैखानसपिता तेन गतः स्वर्गं स्तुतो गणैः। राजानमन्तरिक्षाच्च शुद्धां गिरमभासत। स्वस्त्यस्तु ते। त्र संयुक्त्वा स त्रिदिवं गतः। एवं यः कुरुते राजन् मोक्षदैकादशीमिमाम् तस्य पापं क्षयं याति मृतो मोक्षमवाप्नुयात् नातः परतरा काचीन् मोक्षदा विमला शुभा पुण्य संख्यातु तं तेषां वै न जानेऽहं तु यैः कृता चिन्तामणि समाहेशा स्वर्ग मोक्ष प्रदायिनी। जय जय श्री ब्रह्मांड पुराणे मार्गशीर्षे शुक्लैकादशी व्रतं माहात्म्यं नारायणार्पणमस्तु। माटी मिथिला के YouTube channel पर आप सभी का स्वागत है। इस पेज को लाइक, सब्सक्राइब और कमेंट ज़रूर करें। धन्यवाद।